वासुदेवाय। अथैकोनविंशोऽध्यायः। श्रीशुक उवाच। किं पुरुषे वर्षे भगवन्तमादिपुरुषं लक्ष्मणाग्रजं सीताभिरामं रामं तच्चरणसन्निकर्षाभिरतः परं भागवतो हनुमान सह किं पुरुषैरविरत भक्तिरुपास्ते आष्टिसेडेन सह गन्धर्वैरनुगीयमानां परम कल्याणीं भर्तृभगवत्कथां समुपशृणोति स्वयं चेदं गायति। ॐ नमो भगवते उत्तमश्लोकाय नम आर्यलक्षणशीलव्रताय नम उपशिक्षितात्मन उपासितलोकाय नमः साधुवादनकषडाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नम इति। यत्तद्विशुद्धानुभवमात्रमेकं स्वतेजसा ध्वस्तगुणव्यवस्थं प्रत्यक्प्रशान्तं सुधियोऽपि लम्भनं यनामरूपं निरहं प्रपद्ये मर्त्यावतारस्त्वह्यमर्त्यशिक्षणं रक्षो वधायैव न केवलं विभोः कुतोऽन्यथा स्याद्रमतः स्वात्मनः सीताकृतानि व्यसनानीश्वरस्य न वै स आत्मात्मवतां सुहत्तमः सक्तस्त्रिलोक्यां भगवान् वासुदेवः न स्त्रीकृतं तस्मलमश्नुवीत न लक्ष्मणं चापि विहातुमर्हति न जन्मिनो न महतो न सौभगं न वाङ् न बुद्धिर्न कृतिस्तोऽस्य हेतुः तैर्यद्विशिष्टानपि नो वनौकसश्चकार सख्येवत लक्ष्मणाग्रजः सुरो सुरो वाप्यथवा नरो नरः सर्वात्मना यः सुकृतज्ञमुत्तमं भजेति रामं मनुजाकृतिं हरिं य उत्तराननि यत्कौसलान्दिवमिति भारतेऽपि वर्षे भगवान् नरनारायणाख्याय आकल्पान्तमुपचित धर्मज्ञानवैराग्यैश्वर्योपशमो परमात्मोपलम्भनमनुग्रहायात्मवतामनुकम्पया तपो व्यक्तगतिश्चरति। तं भगवान् नारदो वर्णाश्रमवतीभिर्भारतीभिः प्रजाभिर्भगवत्प्रोक्ताभ्यां साङ्ख्ययोगाभ्यां भगवदनुभावोपवर्णनं सावर्णैरुपदेक्ष्यमाणः परं भक्तिभावेनोपसरति इदं चाभिगृणाति। ॐ नमो भगवते उपशमशीलायोपरतानात्म्याय नमो किञ्चन वित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परमगुरवे आत्मारामाधिपतये नमो नम इति। गायति चेदं कर्तास्य सर्गादिषु यो न बध्यते न हन्यते देहि गतोऽपि दैहिकैः द्रष्टुर्न द्रव्यस्य गुणैर्विदुष्यते तस्मै नमो सत्यविविक्तसाक्षिणे। इदं हि योगेश्वरयोगिनैपुणं हिरण्यगर्भो भगवान् जगादि यदन्त्यकाले त्वयि निर्गुणे मनो भक्त्या दधीतोज्झितदुष्कलेवरः यथैहि कामुस्मिककामिलम्पटः सुते सुदारे सुधनेषु चिन्तयन् शङ्कित विद्वान् कुकलेवरात्ययात् यस्तस्य यत्नः शमेव केवलं तन्नः प्रभो त्वं कुकलेवरार्पितां त्वन्माययाहं ममतामदोक्षज भिन्द्यामि येनासु वयं सुदुर्भिदां विदेहि योगं त्वयि नः स्वसाभमिति। भारतेऽप्यस्मिन् वर्षे सरिच्छैलाः सन्ति बहवो मलयो मङ्गलप्रस्थो मैनाकस्त्रिकूटऋषभः कूटकः कोल्लकः सह्यो देवगिरिऋष्यमूकः श्रीशैलो वेङ्कटो महेन्द्रो वारिधारो विन्ध्यः सुप्तिमान् रक्षगिरिः पारियात्रो द्रोणश्चित्रकूटो गोवर्धनो रैवतकः ककुहो नीलो गोकामुक इन्द्रकीलः कामगिरिरिति चान्ये च शतसहस्रशः शैलास्तेषां नितम्ब प्रभवा नदा नद्यश्च सन्त्यसङ्ख्याताः एतासामपभारत्यः प्रजानामभिरेव पुनन्ति नामात्मना चोपस्पृशन्ति चन्द्रवसा ताम्रपर्णी अवटोदाकृतमाला वैहायसी कावेरी वेणी पयस्विनी शर्करावर्ता तुङ्गभद्रा कृष्णा वेण्या भीमरथी गोदावरी निर्विन्ध्या पयोस्नी तापी रेवासुरसा नर्मदा चर्मणवती सिन्धुरन्ध्रः सोणश्च नदौ महानदी वेदस्मृतिर्ऋषिकुल्या त्रिसामा कौशिकी मन्दाकिनी यमुना सरस्वती दशद्वती
जयन्ती गोमती सरयूरोधस्वती सप्तवती सुसोमा शतद्रुश्चन्द्रभागा मरुद्वृधा वितस्ता असिक्नी विश्वेति महानद्यः। अस्मिन्नेव वर्षे पुरुषैर्लब्धजन्मभिः शुक्ललोहित कृष्णवर्णेन स्वारब्धेन कर्मणा दिव्यमानसनारकगतयो बहवै आत्मन् आनुपूर्वेण सर्वा ह्येव सर्वेषां विधीयन्ते यथा वर्णविधानमपवर्गश्चापि भवति। योऽसौ भगवति सर्वभूतात्मन्यात्मये निरुक्ते निलयने परमात्मनि वासुदेवेनन्यनिमित्तभक्तियोगलक्षणो नानागतिनिमित्ता विद्याग्रन्थिरन्धनद्वारेण यदा हि महापुरुषपुरुषप्रसङ्गः एतदेव हि देवा गायन्ति अहो अमीषां किमकारिशोभनम् प्रसन्न एषां स्विदुत् स्वयं हरिः यैर्जन्म लब्धं रसुभारिताजिरे मुकुन्द सेवौपैकं स्पृहाहिनः किं दुष्करैः क्रतुभिस्तपोव्रतैर्दानादिभिर्वाद्युजयेन फल्गुना न यत्र नारायणपादपङ्कज स्मृतिः प्रमुष्टातिशयेन्द्रियोत्सवात् कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभुजयो वरम् क्षणेन मर्त्येन कृतं मनस्विनः सन्न्यस्य संयात्यभयं पदं हरेः न यत्र वैकुण्ठे कथा सुधापगा न साधिवो भागवतास्तदाश्रयाः न यत्र यज्ञेश मखामहोत्सवाः सुरेश लोकोऽपि न वै ससेव्यताम् प्राप्ता न जातिं तुहि ये च जन्तवो ज्ञानक्रियाद्रव्यकलापसंवृताम् न वैयतेरन्न पुनर्भवायते भूयो वनौका इव यान्ति बन्धनम् यैः श्रद्धया बर्हिषि भागसो हवे निरुक्तमिष्टं विधिमन्त्रवस्तुतः एकः पृथङ् नामभिराहुतो मुदा गृह्णाति पूर्णः स्वयमाशिषां प्रभुः सत्यं सत्यर्थितमर्थितो नृणां नैवार्थदो यत् पुनरर्थिता यतः स्वयं विधत्ते भजतामनच्चिता मिच्छापि धानं निजपादपल्लवम् यद्यत्र नः स्वर्गसुखाविशेषितं सृष्टस्य सूक्तस्य कृतस्य शोभनम् तेनाजिनाभिः स्मृतिमज्जन्मनः स्यात् वर्षे हरिर्यद्भजतां शन्तनोति। श्रीशुक उवाच जम्बूद्वीपस्य च राजन्नुपद्वीपानष्टौ हैक उपदिशन्ति सगरात्मजैरस्वान्वेषण इमां महीम् परितो निखनद्भिरुपकल्पितान् तद्यथा स्वर्णप्रस्थश्चन्द्रशुक्ल आवर्तनो रमणको मन्दरहरिणः पाञ्चजन्यः सिंहलो लङ्केति एवं तव भारतोत्तम जम्बूद्वीपवर्षविभागो यथोपदेशमुपवर्णित इति। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे जम्बूद्वीपवर्णनं नामैकोनविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।